प्रार्थना मेरा मनसि भवन्तः मनसि कुर्वन्तु प्रार्थना प्रति कक्षं मनसि क्रियते बहुभ्यः बह्वीभ्यः कक्षाभ्यः तथैव विकल्पप्रदर्शनार्थम् इत्यस्य विवरणं तस्यां कक्षायां वयं चिन्तितवन्तः अनुपपद्ये इति पदस्य अनुवृत्तिः भवति एकः कल्पः अत्र उपसर्गे इत्यनेनापि तदेव उच्यते इति अन्यः कल्पः परन्तु उभाभ्यामपि कल्पाभ्याम् एकमेव उच्यते इति मत्वा तथा उक्तम् इति भासते तस्य इतोपि चिन्तनं कर्तव्यमस्ति अग्रिमव्याख्यानेषु वयं पश्यामः एतत् सम्बन्धं किमपि भवति तर्हि तत्र अस्माकम् इतोपि स्पष्टता भवति एकं क्षणं मम पुस्तकम् उद्घाटयामि प्रथमं तदा किञ्चित् इदानीमेव आगतः इति कृत्वा सङ्गणके अपि पुस्तकानि उद्घाटितानि न सन्ति एकं क्षणं सत्सूत्रिशक्ति तदेव विकल्पप्रदर्शनम् इत्युक्ते पक्षभेददर्शनम् इत्याशयः अत्र पक्षभेदः अस्ति इति वक्तुं नाम एवम् उक्तम् इति दृश्यते नाम तस्मिन् सूत्रे वदसुपिके च इत्यत्र अनुपसर्गे इति पदस्य अनुवृत्त्या वा अथवा अनेन नाम उपसर्गेपि इति पद उच्चारणेन वा तत्र सिद्ध्यति नाम एवं विकल्पः अस्ति इति प्रदर्शयितुमेव नाम एवम् उक्तं वा इति दृश्यते विकल्पप्रदर्शनार्थं कर्तव्यं कः विकल्पः अनुपसर्गे अपि उपसर्गेपि इत्युक्तम् इति कृत्वा उपसर्गसंज्ञा सहिते सुबन्ते उपपदे उपसर्गसंज्ञा रहिते सुबन्ते च उपपदे सदाधिधातुभ्यः क्विप्रत्ययः भवति इति सूत्रार्थः इदानीम् अत्र विकल्पः इत्युक्ते नाम क्विप्रत्ययविकल्पः इत्येव नाम दृश्यते अत्रापि नाम उभाभ्यामपि उपसर्गेपि नाम इति अस्ति इति कृत्वा नाम अनुपसर्गे इत्यस्य अनुवृत्त्या अयमेव अर्थः लभ्यते अत्र उपसर्गेपि इति कथनेनापि अयमेव अर्थः लभ्यते इति कृत्वा नाम एवं कथनेन विप्रत्ययविकल्पः अत्र भवति इति वक्तुं नाम नाम एवम् उक्तम् इति अपरे मन्यन्ते विकल्पः इत्युक्ते कस्य विकल्पः इत्युक्ते विप्रत्ययस्य विकल्पः विकल्पः इति इदानीं वयं नाम मत्वा अग्रे गच्छामः पुनः अग्रिमकक्षा नाम अन्यत्र व्याख्यानेषु पुनः एतद् विकल्पप्रदर्शने किमपि अस्ति वा न वा इति पश्यामः तदा अस्माकं पुनः अत्र आगत्य
नाम किञ्चित् स्पष्टं ज्ञानं भवितुमर्हति। इदानीम् अत्र एकदेवमेव बुध्यते। वयं पुनः विचारयामः एतत् सम्बद्धं किमपि अन्यत्र उक्तं वा न वा इति, तदा इतोपि नाम स्पष्टता स्यात्। अनन्तरम् अपरेत्याहुः इति पुनः अन्यः पक्षः। नाम अत्र एकमेव प्रयोजनमिति नास्ति, बहूनि प्रयोजनानि सन्ति। यदि वरसुप्यच्च इति प्रयोजनं न भवति तर्हि अन्यत् प्रयोजनमेव अस्ति। किम् अन्यत् प्रयोजनम् इत्युक्ते स्पृशोऽन्तकेऽस्मिन् इत्यादिकं। स्पृशोऽन्तकेऽस्मिन् इत्यादिकम् अस्ति प्रयोजनम्। एवं कथनेन स्पृशोऽन्तकेऽस्मिन् इति सूत्रे सुबन्ते उपपदे इत्यस्ति। उदकभिन्ने सुबन्ते उपपदे इत्यस्य अर्थः कः इत्युक्ते उदकभिन्ने उपसर्गसंज्ञारहिते सुबन्ते उपपदे इत्येव वक्तव्यम्। एवं कथनात् उपस्पृशति संस्पृशति इत्यादिषु उपयुज्योपसर्गपरकस्पृशधातोः समित्युपसर्गपरकस्पृशधातोश्च क्विप् प्रत्ययः न भवति। स्पृशोऽनुदके क्विन् इत्यत्र अनुदके सुबन्ते उपपदे स्पृशधातोः क्विन् प्रत्ययः भवति इत्यर्थः। तत्र अनुदके सुबन्ते उपपदे नाम सुबन्तेन उपसर्गरहितमेव ग्राह्यं। तेन अनुदके उपसर्गसंज्ञा रहिते सुबन्ते उपपदे स्पृशधातोः क्विन् प्रत्ययः भवति इति वक्तव्यम्। एवं कथनेन उपस्पृशति संस्पृशति इत्यर्थेषु सम् इत्युपसर्गपूर्वकात् स्पृशधातोः क्विन् प्रत्ययः न भवति इति अत्र एकं प्रयोजनमुक्तं। तत्र पुनः अनुपसर्गे इति अनुवर्तते वा इत्युक्ते नानुवर्तते इत्येव आशयः। अस्मिन् विषये अस्माभिः गतकक्षायां चिन्तितं। नाम अनुपसर्गे अनुवर्तते इति उक्तं। कथम् उक्तम् इत्युक्ते प्रायः नाम पुस्तकेषु अष्टाध्यायीपुस्तकेषु सर्वत्रापि नाम आतोनुसर्गेकः इत्यादिषु सूत्रेषु अनुपसर्गे इत्यस्य संख्या नाम एतदनन्तरमपि अस्ति। नाम एतां संख्यां स्वीकृत्य अत्र अनुवर्तते इति आपाततः उच्यते। परन्तु नाम आतोनुसर्गे इत्यस्य अनुपसर्गे इति पदं किञ्चित् नाम मण्डूकप्लुतिम् आश्रित्य नाम यत्र अपेक्षते व्याख्यानादिषु यत्र अस्ति तत्रैव अस्ति इति मन्तव्यम्, अन्यत्र नास्ति। अनुवर्तते तदेव अस्माभिः इतः पूर्वमपि दृष्टं। नाम अनुवर्तन्ते च नाम विधयः न हि अनुवर्तनादेव भवन्ति, किं तर्हि यत्नात् भवन्ति इति भाष्यं तत्र प्रमाणम्। अनुवर्तन्ते च नाम विधयः न हि अनुवर्तनादेव भवन्ति। नाम अनुवृत्तिमात्रेणेव सर्वं तत्र तिष्ठति इति आशयः नास्ति। अत्र तस्य सम्बन्धः अस्ति इति कश्चन यत्नः अस्ति चेदेव तस्य अनुवृत्तस्य तत्र अन्वयः कर्तव्यः। यत्र एवंविध यत्नः नूतनतया न दृश्यते तत्र अनुवृत्त्या लब्धस्यापि अन्वयः न भवति सूत्रेषु। अतः एव अत्र उक्तं स्पृशोऽन्तके क्विन् इत्येतत् उदाहरणं उपपन्नं भवति। अन्यथा अत्र इदम् उपपन्नमेव न भवति। एतत् स्पृशोऽन्तके क्विन् इति केवलं न्यासपक्षे एव नास्ति, पदमञ्जरीपक्षे अन्यत्र सर्वत्रापि नाम इदमेव प्रयोजनम् इति उच्यते। अस्य सूत्रस्य नाम अस्य ज्ञापकस्य किं प्रयोजनम् इत्युक्ते स्पृशोऽन्तके क्विन् इत्यत्र सुबन्तपदेन उपसर्गसंज्ञा रहितस्यैव सुबन्तस्य ग्रहणमिति ज्ञापनार्थमेव। एतद् अनुपसर्गे इति अनुवृत्त्या न सिद्ध्यति। अनुपसर्गे इति अनुवर्तते वा इत्युक्ते नानुवर्तते। यदि नाम नानुवर्तते इत्युक्ते अस्मिन् सूत्रे तस्य अनुपसर्गे इत्यस्य सम्बन्धः एव नास्ति इति एकः पक्षः। द्वितीयम् अनुवर्ततां नाम परन्तु तस्य अत्र अन्वयः न भवति। स्पृशोऽन्तके क्विन् इत्यस्य नाम सूत्रस्य पदसमूहेषु तस्य अन्वयः न भवति, असम्बद्धं तत् तिष्ठति। यदि तत्रापि सम्बध्यते इत्युच्यते तर्हि एतद् अत्र उक्तं सर्वमपि असङ्गतं भविष्यति इति कृत्वा तथा उच्यते। तदेव एवं मत्वा एव तस्य इदं प्रयोजनमिति इदं तु स्पष्टं प्रयोजनमिति न्यासकाराणां मतम्।
इदं तु स्पष्टं प्रयोजनं नाम अत्र बाधरहितं प्रयोजनम् इदमेव बाधरहितम् इति कथम् उच्यते नाम वक्तुं शक्यते अनुपसर्गे इति तत्रापि अनुवर्तते एव खलु इत्युक्ते नानुवर्तते काष्ठकाराणां नाम न्यासकाराणां मतम् आश्रित्य न भवति तस्य सम्बन्धः नास्ति नाम पदमञ्जरीकाराणां मतेपि एवमेव भवति अत्रापि तथैव उच्यते स्पष्टं प्रयोजनम् एवम् इत्येव उच्यते गतकक्षायां वयं नाम न्यासं दृष्टवन्तः इदानीं पदमञ्जरी दृश्यते पदमञ्जरी दृश्यते अत्र पदमञ्जर्यां किम् उक्तम् आरम्भे सत्सु अतः प्रभृति नाम अतः प्रभृति इति प्रतीकमुक्तं सुपि इत्यनुवर्तते कर्मग्रहणं तु स्पृशोऽन्तके क्विन् इति अतः प्रभृति न व्याप्रियते स्पृशोऽन्तके क्विन् इत्यारभ्य कुत्रापि कर्मफलं न व्याप्रियते नाम कर्मफलं सम्बद्धं न भवति इति तत्र अर्थः इदानीम् अतः प्रभृति इति प्रयोगस्य साधुताशङ्का अतः प्रभृति इति प्रयोगः कथं युज्यते प्रभृतिशब्दयोगे अतः इति तसिलन्तस्य प्रयोगः कथम् उपपन्नः भवति इति प्रश्नः अतः प्रभृति प्रभृति शब्दः अत्र अस्ति प्रभृतियोगे अतः इदानीम् अतः इति तसिलन्तं तसिल् प्रत्ययस्य पञ्चम्यास्तसिल् इति तत्र तसिल् प्रत्ययस्य पञ्चम्यन्तत्वं निमित्तम् एवञ्च अतः इति पञ्चम्यन्तं कथम् अतः प्रभृति इत्यत्र नाम अतः इति पञ्चम्यन्तयोगे प्रतिशब्दः कथं युज्यते अथवा प्रभृतिशब्दयोगे अतः इति पञ्चम्यन्तं कथं युज्यते इति प्रश्नः तस्य समाधानम् उच्यते अतः प्रभृति भाष्यकारप्रयोगात् प्रभृतिशब्दयोगे पञ्चमी भाष्यकारैः अतः प्रभृति इति प्रयुक्तम् अतः भाष्यकाराणां प्रयोगमाश्रित्य प्रभृतिशब्दयोगे पञ्चमी अपि भवति तदेव आरभ्यशब्दयोगे अपि पञ्चमी भवति प्रभृति आरभ्य इति उभयोः समानार्थकत्वं तमारभ्य इति वक्तव्यं यतः आरभ्य इति ल्यबन्तपरं ल्यबन्तस्य किम् आकाङ्क्षा भवति इत्युक्ते कर्माकाङ्क्षा भवति मासमारभ्य अथवा दिनमारभ्य इमां घण्टाम् आरभ्य मया इदं कर्म क्रियते सर्वत्रापि आरभ्य इत्यस्ति तत्र कर्म नाम अवश्यं भवति अतः तत्र द्वितीया भवेत् तद्वदेव प्रभृतिशब्दयोगेपि द्वितीया भवेत् परन्तु अत्र पञ्चमी कथं भवति इत्युक्ते भाष्यकारप्रयोगादेव भवति इदम् अन्यत्र न्यासादिषु न विचारितं नोतन्त्या अत्र उक्तं प्रभृतिशब्दयोगे आरभ्यादिशब्दयोगे च पञ्चमी विभक्तिरपि भवति पञ्चमी एव भवति इति नास्ति पञ्चमी अपि भवति तदत्र उच्यते प्रभृतिशब्दयोगे पञ्चमी भाष्यकारप्रयोगः एव अत्र प्रमाणान्तरम् अत्र नास्ति अनन्तरं तदेव अस्य प्रयोजनं किम् इत्युक्ते नाम उपसर्गेऽपि इत्यस्य प्रयोजनं किम् इत्युक्ते वदसुपिक्यप्च इति प्रयोजनद्वितीयं दर्शिता तदेव प्रयोजनस्य इदमेकम् उदाहरणम् एवंविध उदाहरणानि बहूनि सन्ति इति ज्ञातव्यम् इदमेकमेव उदाहरणं नास्ति तदेव अत्र उच्यते अत्र हि अनुपसर्गे इति वर्तते तस्मात् अनुपसर्गे स्पृशोऽन्तके इत्यादौ प्रयोजनं द्रष्टव्यम् अत्र फलसुपिक्यप्च इति सूत्रे गतवचर इति सूत्रात् अनुपसर्गे इति वर्तते अतः अस्य ज्ञापकस्य प्रयोजनं किम् इत्युक्ते स्पृशोऽन्तके इत्येव इत्यादौ इत्येव नास्ति स्पृशोऽन्तके इत्यादौ द्रष्टव्यम् सर्वैः पदमध्ये दृश्यते खलु
उपपद एव ज्ञापकत्वं किम् इत्युक्ते उपसर्गसंज्ञके सुबन्ते उत्पदे स्पृशुधातोः क्विन् प्रत्ययः न भवति इति ज्ञापकम्। इदानीं षट्सूत्विषये इति सूत्रे किं ज्ञापितम् इत्युक्ते अस्मिन् सूत्रे एव सुबन्तपदेन उपसर्गसंज्ञा सहितमपि सुबन्तं गृह्यते। एतत् सूत्रं त्यक्त्वा अन्यत्र सूत्रेषु सुपीति पदेन उपसर्गसंज्ञा रहितमेव सुबन्तं ग्राह्यम्, उपसर्गसंज्ञा सहितं सुबन्तं नैव ग्राह्यम् इति अत्र ज्ञापितं। काशिकामूले सा पङ्क्तिः तदेव अस्ति। अन्यत्र सुग्रहणे उपसर्गग्रहणं न भवति। अन्यत्र सुग्रहणे यत्र यत्र सूत्रे सुग्रहणम् अस्ति तत्र उपसर्गसंज्ञा रहितमेव गृह्यते। अत्र अस्मिन् सूत्रे तथा न, अस्मिन् सूत्रे उपसर्गसंज्ञा सहितं रहितं च गृह्यते। एवं च अस्य प्रयोजनं किम् इत्युक्ते स्पृशोऽन्तके किम् इत्यादौ प्रयोजनं द्रष्टव्यम् इति अत्र उक्तम्। अत्रैव नाम पदमञ्जर्यां वरसुपिकेप्च इति सूत्रे सम्यक् विचारितम्। अस्य विषये विचारः तत्र कृतः। वरसुपिकेप्च इति सूत्रस्य पदमञ्जरीम् एकवारं तस्मिन् दिने प्रायः वयम् अवश्यं दृष्टवन्तः एव इति मन्ये। इदानीं तत्र सम्यक् उक्तं। तत्र किम् उक्तम् इत्युक्ते वरसुपिकेप्च इति सूत्रे अनुसर्गे इति पदं नानुवर्तते एव इति तत्र नाम पदमञ्जरी कर्तृभिरेव निश्चितम्। एकं क्षणम् इदानीं नाम वरसुपिकेप्च इत्यत्र तदेव विचार्यते। पदमञ्जर्यां तथैव अस्ति। इतः पूर्वं आगतं पुस्तक उद्घाटनानन्तरमेव तदागच्छेत्। एवम् अनुपसर्गे इति वर्तते इति सत्सूद्विषये इत्यादौ सूत्रे वक्ष्यति उपसर्गग्रहणं ज्ञापकम् अन्यत्र सुग्रहणे उपसर्गग्रहणं न भवति इति। तच्च अवश्यं तथैव आश्रयणीयम्। तस्य प्रयोजनानि अन्यानि प्रयोजनानि अत्र उक्तानि। सुप्यजातो निनिस्ताच्छील्ये एवं स्पृशोऽन्तके क्विन् इत्यादौ उपसर्गग्रहणं मा भूदिति। ततश्च इह ततश्च नार्थः इह अनुपसर्गग्रहणानुवृत्त्या। एवञ्च वरसुपिकेप्च इति सूत्रे अनुपसर्गे इत्यस्य अनुवृत्त्या अर्थः कोऽपि नास्ति, प्रयोजनं किमपि नास्ति। क्वचित् तस्य स्वरितत्वं गणपतचरसूत्रे अनुपसर्गे इत्यस्य स्वरितत्वं स्वीकृत्य अनुवृत्तिः अस्ति इति उच्यतां, परन्तु तस्य लाभः कोऽपि नास्ति। यतः तस्य अनुपसर्गे इति अनुवृत्त्या यः अर्थः सिद्ध्यति सः अर्थः प्रकारान्तरेण अवश्यं नाम वक्तव्यमेव भवति। अन्यत्र तद् वक्तव्यमिति कृत्वा तदत्रापि उपयुक्तं भवति। एवञ्च अस्य अनुवृत्तिः नापेक्षिता। लौकिकदृष्टान्तः एव अस्माकं सर्वदा शरणम्। इदानीं नाम शर्करा अपेक्षिता दुग्धपानस्य वा अथवा चायपानस्य वा शर्करा अपेक्षिता। शर्करा सर्वस्यापि कृते दुग्धपानस्य वा नाम चायपानस्य वा काफीपानस्य वा सर्वस्यापि पानस्य शर्करा सदृशं किमपि द्रव्यादिकम् अपेक्षितम्। इदानीं कश्चित् केवलं दुग्धपानार्थमेव शर्कराम् आनयति, तर्हि तस्य लाभः भवति वा? केवलं दुग्धपानार्थमेव शर्कराम् आनयितुं गच्छति। तस्य बहूनि प्रयोजनानि सन्ति शर्करया साध्यमानानि, परन्तु केवलम् एकस्य कृते एव तद् आनयनं किमर्थम्? द्वौ पुत्रौ एकः गतः शर्कराम् आनयितुं केवलं दुग्धपानस्य कृते, अन्यः गतः शर्कराम् आनयितुं सर्वेषां पदार्थानां कृते। इदानीं प्रथमस्य गमनं किमर्थम्? द्वितीयः गच्छति तर्हि अलं, द्वितीयः गत्वा
शर्कराम् आनयति तेन प्रथमस्यापि अर्थः सिद्ध्यति प्रथमस्यापि प्रयोजनं सिद्ध्यति दुग्धपानमपि मधुरं भविष्यति द्वितीयः एवं न मन्यते अहं प्रथमाय कृते ददामि शर्कराम् इति सः न मन्यते सः ददात्येव इदानीं द्वितीयस्य नाम तावत् एकेन इदमुच्यते तर्हि पर्याप्तं नाम एकः सामान्यतया सर्वस्य कृते वदति अपरः केवलम् एकस्य कृते वदति इति कृत्वा यः सामान्यं नाम सर्वस्य कृते वदति तस्य कथनं पर्याप्तं तस्य कथनम् अर्थवत् प्रयोजनवत् भवति तच्च अत्र अस्मिन् सूत्रे सत्सूद्विषयति सूत्रे उपसर्गेऽपि इति कथनसदृशम् वारसुट्केप्च इत्यस्य तद् अत्र पदमञ्जरीकर्तृभिः वारसुट्केप्च इति सूत्रे उच्यते एतत् अस्माभिः सत्सूद्विषयति सूत्रमारभ्य न वारसुट्केप्च इत्यस्मात् उक्तं तत्र नानुवर्तते नार्थः अनुपसर्गग्रहणानुवृत्त्या नावश्यकम् इत्युक्ते अनुवर्तते चेदपि लाभः नास्ति तस्य लाभः प्रकारान्तरेण सिद्धः तदेव नाम भाष्ये इतः पूर्वमपि उक्तं बहुवारम् उक्तं न हि अनुवर्तन्ते चेत् नाम विधयः न हि अनुवर्तनादेव भवन्ति किं तर्हि यत्नात् भवन्ति इदानीम् अत्र अनुवर्तते इत्युच्यतां वारसुट्केप्च इति सूत्रेपि अनुपसर्गे च अनुवृत्तम् अनुवर्तते इति कथनमात्रेण तस्य तस्मिन् सूत्रे अन्वयः भवेत् इति नास्ति नाम किमपि राजाज्ञार्थं यदि तस्य अनुवर्तते इति वक्तुं किमपि यत्नः सूत्रकारेण वा भाष्यकारेण वा कृतश्चेदेव तस्य अन्वयः भवति अन्यथा तत् अनन्वितं सत् तिष्ठति अनुपसर्गे इति पदम् तदेकम् अथवा मण्डूकम् आश्रयामः तर्हि तन्नानुवर्तते उत्तरसूत्रे यत्र अपेक्षिते तत्र गच्छति अत्र तस्य प्रयोजनं नास्ति इति कृत्वा नानुवर्तते एव अनुवर्तते चेदपि अनन्वितः सन् तिष्ठति सः शब्दः यदि नानुवर्तते तर्हि अयम् अर्थः अपेक्षितः अर्थः प्रकारान्तरेण सिद्ध्यति अतः तस्य अनुवृत्तेरपेक्षा एव नास्ति अतः इदानीं किं जातं वारसुट्केप्च इत्यस्य अनुपसर्गे इति नापेक्षितं अनुवर्तते वा नापि वा चिन्ता नास्ति परन्तु सुप्यजातो निविष्टाच्छील्ये इत्यादि सिद्धये अवश्यम् अन्यत्र सुग्रहणेन उपसर्गसंज्ञारहितमेव ग्राह्यम् इति ज्ञापकत्वम् अपेक्षितमेव इति अत्र पदमञ्जर्याम् उक्तं वारसुट्केप्च इति सूत्रे अत्र उक्तम् इति कृत्वा सत्सूद्विषयति सूत्रे तस्य विवरणं किमपि न उक्तम् एतावत्पर्यन्तं स्पष्टं वा सर्वेषां तच्च अवश्यं तथैव आश्रयणीयम् किम् आश्रयणीयम् उपसर्गग्रहणेन नाम ज्ञापकत्वम् आश्रयणीयमेव तथैव किमर्थम् इत्युक्ते स्पृशोऽन्तके सुप्यजातो निमित्ताच्छील्ये इत्यादौ उपसर्गग्रहणं मा भूदिति अत्र बहूनि प्रयोजनानि सन्ति इति कृत्वा एतदेव अस्माभिः अङ्गीकर्तव्यम् एतद् अवश्यम् अङ्गीकर्तव्यम् इति अत्र उक्तम् इति कृत्वा नाम वारसुट्केप्च इत्यत्र उक्तम् इति कृत्वा सत्सूद्विषयति सूत्रे नोक्तम् सत्सूद्विषयति प्रकृतसूत्रे अस्मिन् विषये महाविचारः न कृतः प्रयोजनदिगीं दर्शिता अत्र हि अनुपसर्गे इति वर्तते तस्मात् स्पृशोऽन्तके इत्यादि द्रष्टव्यम् इति स्वोक्तस्य वचसः विरोधः एव दृश्यते अत्र सर्वैः गृहीतं वा विरोधः नाम इदानीं वारसुट्केप्च इत्यत्र किम् उक्तं इदं प्रयोजनमेव नास्ति सुप्यजातो निमित्ताच्छील्ये इत्यादिकमेव प्रयोजनम् इत्युक्तम् अत्र किम् उक्तम् अनुपसर्गे इति वर्तते अनुवर्तते एव तस्मात्
अत्र ज्ञापकस्य उदाहरणं किं भवति इत्युक्ते स्पृशोनुकेतुम् इत्येव भवति। विरोधः इत्युक्ते तत्र नार्थः इति कथनेन तस्य अनुवृत्तिरेव निष्फला इत्युक्तम्। इदानीम् अनुवर्तते इति कथनेन अनुवृत्तिः निष्फला नास्ति इत्युक्तम्। एवं कृत्वा विरोधः अस्ति। तदेव उच्यताम्। तदेव न विचारः एवमेव भवति। विचारः इत्युक्ते विचारः एव। एवञ्च अग्रे सरामः। अत्र किं जातं सुमतेरिति न्यायस्य तुल्यत्वात् दैवादिकस्यापि अग्रहणं। नाम यथा तौदादिकस्य ग्रहणं नास्ति तद्वत् दैवादिकस्य ग्रहणमपि नास्ति, केवलम् आदादिकस्य एव ग्रहणमस्ति इति मूले सत्सु इत्यत्र सुपदेन कस्य ग्रहणम् इत्यस्य विवरणमिदम्। अनन्तरम् उदाहरणेषु गम्यते शुचिषद् इति छान्दसोऽयं प्रयोगः। शुचिषद् तदेव शुचौ सीदति इत्यर्थे शुचि चुपपदपूर्वक षड्ल धातोः अनेन सूत्रेण विप्रत्ये शुचिषत् इति भवति वेदे छान्दसमेतत्। छान्दसम् इति कृत्वा पूर्वपदात् इति सूत्रेण मूर्धन्यादेशः भवति। नाम वस्तुतः धात्वादेशः सः इति सूत्रेण शकारस्य स्थाने सकारः आगतः, शकारस्य स्थाने सकारः आगतः इति कृत्वा आदेशप्रत्यययोः इति सूत्रेण नित्यं दन्त्यसकारस्य स्थाने मूर्धन्यशकारः भवितव्यः। परन्तु तस्य सात् पदाद्योः इति निषेधः अस्ति। सात् पदाद्योः इति निषेधः अस्ति इति कृत्वा मूर्धन्यादेशः नैव स्यात्। एवम् अप्राप्तस्य मूर्धन्यादेशस्य वेदे विधानमस्ति। पूर्वपदात् इति सूच्यते। पूर्वपदात् इति सूत्रं किं करोति इत्युक्ते सात्पदाद्योः इति निषेधः यत्र प्राप्नोति तत्र वैदिकपदमस्ति तर्हि सः निषेधः न भवति, मूर्धन्यादेशः भवत्येव इति विदधाति। एवञ्च पूर्वपदात् इति सूत्रेण शक्ते सति शुचिषत् इति सिद्ध्यति। शुचिषद् इति पाठे लौकिकः प्रयोगः। लोके तावत् शुचिषत् इत्येव वक्तव्यम्। अस्य विषये नाम अग्रिमग्रन्थेषु उत्तमः विचारः अस्ति। वयं तत्रैव मूले पश्यामः। अत्र तस्य स्पर्शः न कृतः इति कृत्वा न क्रियते। अनन्तरं कथमत्र नत्वम् अग्रणीः ग्रामणीः इत्यत्र नत्वं कथं भवति? प्रणीः इत्यत्र तावत् अयं प्रश्नः नास्ति, अग्रणीः ग्रामणीः इत्यत्र एव प्रश्नः। तदेव पृच्छ्यते कथमत्र नत्वमिति। ग्रामणी विषयः प्रश्नः, ग्रामणी अग्रणी इति द्वयोः विषयकः प्रश्नः। प्रणीर् इत्यत्र तु उपसर्गावसमासेऽपि इति नत्वम् अस्त्येव, तस्य प्रश्नः एव नास्ति, सूत्रमेव अस्ति प्ரணీ इत्यत्र। ज्ञापकादिति पूर्वपदस्थानिमित्तादुत्तरस्य नैति नकारस्य असंज्ञायामपि नत्वं भवति इति सामान्येन ज्ञापकम् इत्यर्थः। स एषां ग्रामणीः इति सूत्रमस्ति। ग्रामणीः इत्यत्र मूर्धन्यनकारः सूत्रकारैः उच्चारितः अस्ति। एवम् उच्चारणं किं ज्ञापयति इत्युक्ते ग्राम उपपदपूर्वक नी धातोः दन्त्यनकारस्य मूर्धन्यादेशः भवति इति ज्ञापयति वा, अथवा सामान्यतया यत्रापि पूर्वपदमस्ति पूर्वपदात् अनन्तरं नी इति धातुः अस्ति, तत्र नी इति स्वरूपमस्ति, तत्र नी स्वरूपे विद्यमान दन्त्यनकारस्य स्थाने मूर्धन्यादेशः भवति वा इत्युक्ते सर्वमपि पूर्वपदमत्र स्वीकृतं। सर्वस्मादपि पूर्वपदात् उत्तरस्य नी इत्यस्य दन्त्यनकारस्य स्थाने मूर्धन्यादेशः भवति इति वक्तव्यम्। एतदेव ज्ञापकविशेषचिन्तापक्षः। नाम अत्र ज्ञापनेन ज्ञापनं किञ्चिदस्ति, तेन विशेषचिन्तापक्षः इति कश्चन पक्षः, सामान्यचिन्तापक्षः इति कश्चन पक्षः।
इदानीं सामान्यचिन्तापक्षं स्वीकुर्मः तर्हि ग्रामः यथा पूर्वपदं तद्वत् यत्किञ्चित् पूर्वपदमस्ति तदनन्तरं नीधातुरस्ति तत्र नीधातौ विद्यमानस्य व्यञ्जनकारस्य स्थाने मूर्धन्यादेशः भवति। इदं ज्ञापन सामान्यचिन्तामतं ज्ञापनविशेषचिन्तामतं किम् इत्युक्ते पूर्वपदं ग्राम इत्येव पूर्वपदं ग्राम इति पूर्वपदात् उत्तरं यदा नी इति धातुः भवति तदा नी धातौ विद्यमाननकारस्य मूर्धन्यादेशः भवति इति ज्ञापनविशेषचिन्तामतम्। इदानीम् अत्र ज्ञापनसामान्यचिन्तामतमास्ति इति उच्यते। एवञ्च ज्ञापनसामान्यचिन्तामतं कीदृशं यत्किञ्चित् पूर्वपदं तदनन्तरं नी धातुः तत्र नी धातौ विद्यमानदन्त्यस्य नकारस्य मूर्धन्यादेशः। एवं कथनेन अग्रणी इत्यत्र ग्राम इति पूर्वपदं नास्ति चेदपि मूर्धन्यादेशः सिद्ध्यति। सर्वैः गृहीतं वा? तदेव अत्र उच्यते पूर्वपदस्थानिमित्तादुत्तरस्य नयति नकारस्य असंज्ञायामपि नत्वं भवति इति सामान्येन ज्ञापकम् इत्यर्थः। सामान्येन ज्ञापकम् इति कथनेन केवलं ग्राम इत्येव पूर्वपदं नास्ति ग्रामादन्यदपि पूर्वपदम् अस्ति चेदपि तदनन्तरं नी इत्यत्र नकारस्य मूर्धन्यादेशः भवति। एवं कथनेन अग्रणीः इत्यत्रापि नत्वं भवति सिद्ध्यति। तदग्रे उच्यते वाक्यम् अपेक्षितं वा न वा इति अत्रैव किञ्चित् अग्रे उच्यते तदेव अग्रे उच्यते। इदानीं मध्ये यदि ज्ञापनसामान्यचिन्तापक्षः अस्माभिः स्वीक्रियते यत्किञ्चित् पूर्वपदं वयं स्वीकृत्य तदनन्तरं नी धातुं स्वीकुर्मः तर्हि नत्वं भवति इत्यर्थः इदानीमेव उक्तः। तदा ग्रामं नयति इत्यर्थे कर्मण्यन् इति सूत्रेण अनुप्रत्यये सति ग्रामं नयति इत्यर्थे कर्मण्यनि सति तत्र नी धातोः नकारस्य मूर्धन्यादेशः भवति वा न वा इति पुनः प्रश्नः। कर्मण्यन् इदानीं यथा क्विट्टु तथा अन् उभयत्रापि पूर्वपदं ग्राम इति। एवञ्च ग्रामं नयति इत्यर्थे ग्राम नी आ इत्यस्ति नी इत्यत्र ईकारस्य गुणः अयादेशः ग्रामनय इति अस्ति। इदानीं ग्रामनय इत्यत्र दन्त्यनकारस्य मूर्धन्यो भवति वा न वा इत्युक्ते न भवति। किमर्थं न भवति इत्युक्ते अत्र विशेषचिन्तापक्षः स्वीकृतः। कुत्र विशेषचिन्तापक्षः? नी इति शब्दरूपं यत्र अस्ति तत्रैव उत्तरपदे नी इति स्वरूपे नकार ईकार वर्णानुपूर्वी यत्र भवति तत्रैव भवति। नी प्रापणे इति धातोः दन्त्यनकारस्य मूर्धन्यादेशः नास्ति। नीङ् धातोः यत्र नी इति स्वरूपम् अस्ति आनुपूर्वीत्वेन तत्रैव इदं नत्वं भवति। तदेव नीरूपविषयत्वाच्च ज्ञापनस्य नाम केवलं नी इति स्वरूपं यत्र अस्ति तद्विषयमेव इदं ज्ञापनम्। एवञ्च अग्रनयः ग्रामनयः इति भवति तत्र मूर्धन्यः नास्ति। अग्रणीः ग्रामणीः इत्यत्र तु अस्ति। पूर्वपदेन सयेषां ग्रामणीः इति निर्देशे पूर्वपदेन ज्ञापनसामान्यचिन्तापक्षः स्वीकृतः उत्तरपदेन ज्ञापनविशेषचिन्तापक्षः स्वीकृतः। तदेव नी इति उच्चारणेन दीर्घोच्चारणेन ग्रामणी इति दीर्घोच्चारणेन ज्ञायते। तदन्यत् सुपि सर्वत्र सुप् नास्ति नाम इदं नक्तप्रकरणं कुत्र अस्ति रसाभ्यां मनस्समानपदे इति अधिकारे अस्ति। एवञ्च सर्वाद किं द्रष्टव्यं रेवषकारो अत्र सन्ति वा न वा इति नाम स्तः वा न वा इति द्रष्टव्यम्। एवञ्च कर्मण्यन्तु न भवति निरूपविषयत्वात् ज्ञापनस्य। एतावत्पर्यन्तं
नाम अनेन निर्देशेन एवं सिद्ध्यति इत्यादिकं साधितम् अग्रे उच्यते। अन्ये तु अग्रग्रामाभ्यां नैतेति वक्तव्यम् इति वचनात् ज्ञापनमपि तद्विषयं। नाम केवलम् नाम अग्रग्रामपूर्वक नीधातुविषयमेव, तत्रापि नीरूपविषयमेव, एतदुभयमपि नाम वार्तिकेन सिद्ध्यति इति तेषां तात्पर्यम्। अग्रे अन्यत्र ग्रन्थेषु नाम उभयोः मेलनं कृत्वा उच्यते। अत्र पक्षभेदः उक्तः, नाम स एषां ग्रामणीः इति निर्देशेन वा एवं सिद्ध्यति इति एकः पक्षः। अन्येषां पक्षः कः इत्युक्ते, नाम अग्रग्रामाभ्यां नैते इति वक्तव्यम् इति वचनात् ज्ञापनमपि तद्विषयं। ज्ञापनमपि तद्विषयम् इत्युक्ते केवलं ग्रामरूपपूर्वपदं भवेत् इति। एवं नी इति स्वरूपं यत्र अस्ति तत्रैव इति, इदमुभयमपि अनेन वार्तिकेन सिद्ध्यति। नाम अग्रग्रामाभ्यां नैतेः इति वार्तिकमेव इदमुभयमपि नाम ज्ञापयति। नाम पूर्वं सामान्यचिन्तापक्षः विशेषचिन्तापक्षः स एषां ग्रामणीः इति निर्देशेनैव साधितः। स एषां ग्रामणीः इति निर्देशः तत्र ज्ञापकः। इदानीं सः निर्देशः नास्ति, इदं वार्तिकमेव, इदमुभयं ज्ञापयति। अग्रग्रामाभ्यां नैतेरिति वक्तव्यम् इति वचनात् ज्ञापनमपि तद्विषयं। नाम यत्किञ्चित् पूर्वपदमस्ति चेदपि इदमर्थं भवति, परन्तु नी इति स्वरूपम् उत्तरपदे भवेत्, तदा एव भवति, अन्यत्र न भवति। एवम् उक्त्वा अत्र परमञ्जरीपक्षः सम्पन्नः। इतः परं प्रक्रियाकौमुदी अस्माभिः द्रष्टव्यं। भवन्तः नैव अन्यथा चिन्तयन्तु प्रक्रियाकौमुदी किमर्थं दृश्यते इति। प्रक्रियाकौमुदी न दृश्यते तर्हि कौमुदीकाराणाम् आशयः न ज्ञायते। अतः अहं प्रक्रियाकौमुदीं दृष्ट्वा एव अग्रे गच्छामि। प्रायः गच्छामि इत्युक्ते पूर्वं मम अध्ययनकाले एवम् अहं नासम्। मम अध्ययनकाले प्रक्रियाकौमुदी प्रायः नापि उपलभ्यते स्म। प्रक्रियाकौमुदी अस्ति इति मया ज्ञायते, परन्तु तस्य पठनाय वा दर्शनाय वा अवकाशः मया न प्राप्तः। अवकाशः कुत्र क्वचित् नाम आरम्भप्रकरणेषु अन्तर्जाले उपलभ्यते। अहं क्रेतुमपि प्रयत्नं कृतवान्। नाम चौखाम्बा देहलीजनानां दूरवाणीं कृत्वापि, परन्तु प्रक्रियाकौमुदीमपि न प्राप्तवान्। धनं द्विवारं गतं, पुनः तैः प्रेषितं च। इमानि पुस्तकानि न लभ्यन्ते इति। प्रक्रिया सर्वस्यापि एवमेव जातं, प्रक्रियाकौमुद्याः अपि एवमेव जातं। प्रक्रिया इदानीं तदेव अस्माकं संस्कृतशास्त्राणां बलं जातम्। इतः पूर्वम् एतावन्ति पुस्तकानि सन्ति इति मया कानिचन पुस्तकानि नाम्ना ज्ञायन्ते स्म, तावदेव। इदानीं नाम्ना ज्ञानं नास्ति, नाम प्रत्यक्षेन नाम अनुभवः इदानीम् अस्ति अन्तर्जालमहिम्ना। प्रक्रियाकौमुदी यदा न पश्यामः तदा दीक्षितानाम् आशयः अस्माभिः नावगम्यते। ये कौमुदीं निन्दन्ति तेषां प्रक्रियाकौमुद्याध्ययन अभावः एव कारणमिति भासते। दीक्षितानां निन्दनेन लाभः कोऽपि नास्ति। यथा दीक्षितैः स्वसिद्धान्ताः कौमुद्यां न आपाततः दर्शिताः सर्वत्रापि शब्दकौस्तुभे। इदानीं शब्दकौस्तुभपर्यन्तं गन्तव्यम् इत्युक्ते अस्माभिः महान् यत्नः कर्तव्यः। एतावत् सर्वं नाम तैः कृतं वा न वा, अथवा किं कृतं, भगवान् कथं तान् अग्रे सरति इति मया न ज्ञायते, परन्तु निन्दन्ति बहवः। तत्र कारणं सिद्धान्तकौमुद्यामेव ऐनं प्राथम्येन दीक्षितैः सिद्धान्ताः स्वकपोलकल्पिताः स्थापिताः इति चिन्तितमिति मन्ये। मया न ज्ञायते, परन्तु एवं किञ्चित् कारणं भवितुमर्हति। प्रक्रियाकौमुद्यां ये विचाराः सन्ति ते एव किञ्चित् परिष्कृतरीत्या सिद्धान्तकौमुद्यां शब्दकौस्तुभे च सन्ति, प्रौढमनोरमायां च। अतः अस्माभिः नाम प्रक्रियाकौमुदी दृश्यते। प्रक्रियाकौमुद्याः व्याख्यानद्वयमस्ति। यदि भवन्तः इच्छन्ति तर्हि तदपि पश्यन्तु। प्रकाशव्याख्यानं, प्रसादव्याख्यानम् इति व्याख्यानद्वयमस्ति। उभयमपि अन्तर्जाले लभ्यते।
तदपि उभयमपि न्यासादिकम् अनकरोत् एतत् सर्वं पठित्वा एव दीक्षितैः एवं किमर्थम् उक्तं कौमुद्याम् इति अस्माभिः अनुभवेन नाम ज्ञातुं शक्यते। अतः मया प्रक्रियाकौमुदी असकृत् दृश्यते। असकृत् इत्युक्ते प्रायः 3 वर्षेभ्यः एव अहं प्रक्रियाकौमुदीं किञ्चित् बहुवारं पश्यन्। एतत् पूर्वं ग्रन्थनाम्ना मया ज्ञायते स्म, परन्तु पुस्तकरूपेण मया न ज्ञायते स्म। प्रक्रियाकौमुद्यां किमुक्तं येभ्यः सुपि उपपदे उपसर्गे सत्यपि क्विप् स्यात् तावदेव। येभ्यः सुपि उपपदे उपसर्गे सत्यपि क्विप् स्यात्। उपसर्गोक्तेः ज्ञायते अन्यत्र सुबुक्तौ प्रातिग्रहणं नेति। स्पष्टं खलु? अत्र उपसर्गोक्तेः इदं ज्ञायते, अन्यत्र सुबुक्तौ यत्र अस्मिन् प्रकरणे सुपदं प्रयुक्तं तत्र प्रादीनां ग्रहणं नास्ति इति। उपसर्गसंज्ञा रहितमेव गृह्यते, उपसर्गसंज्ञा सहितं न गृह्यते। उपसर्गसंज्ञा सहितं कीदृशम् इत्युक्ते प्रादि, सर्वं प्रादि उपसर्गसंज्ञकम् इति कृत्वा एतद् भिन्नमेव सुपदेन गृह्यते इति उक्तम्। उपसर्गोक्तेः ज्ञायते अन्यत्र सुबुक्तौ प्रादिग्रहणं नेति। उदाहरणानि अग्रे उच्यन्ते। वरसुपिक्यच्च सुपिस्थः इत्यादौ वरसुपिक्यच्च सुपिस्थः इत्यादि स्थलेषु सुप् इति पदम् अनुवर्तते, सुपि इति अनुवर्तते। तत्र सर्वत्रापि प्रादिभिन्नमेव सुबन्तं ग्राह्यं, प्रादिसुबन्तं नैव ग्राह्यं। वेर्लोपः पिप् इत्यत्र पि इत्यस्ति, तस्य सम्पूर्णस्य लोपः भवति चार्यः। शुचिषत्, शुचिषत् इति पूर्वत्र उक्तमेव उदाहरणं शुचिषत् इति अत्रापि उक्तम्। अनन्तरं द्वितीयम् उदाहरणम् उपनिषत् इति अत्र योजितम्। इदमेव कौमुद्यामपि स्वीकृतम्। उपनिषत्, उप इति उपसर्गः, नीच् उपसर्गः, अनन्तरं सल् धातुः। इदानीम् अत्रापि मूर्धन्यादेशः उपनिषत् इत्यत्र। तर्हि मूर्धन्यादेशः अत्र कथं भवति इति विचारः अग्रे क्रियते। तद् प्रक्रियाकौमुदी मूलं दृश्यते, तत्र मूले विचारः नास्ति। अनन्तरम् अन्धसूः प्रसूः सुधातोः उदाहरणद्वयं। मित्रद्वित् तदेव अग्रग्रामाभ्यां नैते नो वाच्यः। इदानीम् इदं वार्तिकम्। अग्रग्रामाभ्यां नैते नो वाच्यः। अग्रग्राम नाम पूर्वपदाभ्यां परस्य नी धातोः दन्त्यनकारस्य स्थाने मूर्धन्यनकारः भवति। अग्रणीः ग्रामणीः। देवराट् अन्यद् उदाहरणं राज् इत्यस्य उदाहरणं देवराट्। एवञ्च अत्र प्रक्रियाकौमुदी सम्पूर्णम्। प्रक्रियाकौमुद्यां किमुक्तं? पूर्वोक्तेव अर्थः उक्तः। वरसुपिक्यच्च इत्येकं प्रयोजनम् इति प्रथमम् उक्तम्। अनन्तरं तत्रापि अनुपसर्गे अनुवर्तते एव खलु इत्युक्ते तत् परित्यज्य पुनः सुपिस्थः इति उदाहरणं तत् स्वीकृतं। तदेव एवम् अग्रग्रामाभ्यां नैतेः नो वाचः इति वाक्यं स्वीकृतम्। मम समयः अस्ति, सर्वेषाम् अस्ति वा न वा न ज्ञायते, अतः मया विलम्बेन प्रवेशः कृतः इति कृत्वा अहं वक्तुं न शक्नोमि। भवन्तः इच्छन्ति चेत् अग्रे सरामः, अन्यथा अग्रिमकक्षायां गच्छामः। एवं सर्वेषाम् इच्छा, मम इच्छा एवम्। धन्यवादः। केषामपि प्रश्नाः अस्ति तर्हि प्रष्टुं शक्यते, अन्यथा अग्रिमकक्षायां गच्छामः। उभयमेकमेव। वचनपदस्य बहवः अर्थाः, वचनपदस्य वार्तिकम् इत्यपि अर्थः। क्वचित् भाष्यकाराणां वचनमपि वचनपदेन गृह्यते। भाष्यकाराणां वाक्यमपि एवं।
बहुत्र पर्यायत्वेन प्रयोगः दृश्यते, तदर्थं मया उच्यते। वचनमन्यत्, वाक्यमन्यत्, वाक्यमन्यत्, परन्तु त्रयाणामपि एकस्मिन् अर्थे प्रयोगः बहुत्र ग्रन्थेषु दृश्यते। एवम्। अस्तु, अग्रिमकक्षायां मेलिष्यामः। చిన్న పాట అయిపోయింది. అయిపోయిందండి. తొందరగా అయిపోయింది పాఠం. తొందరగా అయిపోయింది. నేను లేట్గా జాయిన్ అయ్యాను. నేను లేట్గా జాయిన్ అయ్యాను కదా. ఇంకెందుకు